ओ विश्वानि देव सवितर्दुरितानि परासु वा यद्भद्रं तन्न आसु वा यस्य ज्ञानदया सिन्धोरगाधस्यानघागुणाः सेव्यतामक्षयो धीराः सश्रिये चामृताय च। नमः सर्वेभ्यः भवद्भ्यः श्रोतृभ्यः मन्यः। अस्माभिः गते पाठे यद्यत् पठितं तद् एकवारं स्मरामः। वयं तावत् अमरकोशः इत्याख्यस्य ग्रन्थस्य प्रथमकाण्डस्य स्वर्गवर्गं पठन्तः स्मः। अस्य अस्माकं क्रमे तत्र सप्तचत्वारिंशः पाठः गतपाठः प्रवृत्तः। तत्र अष्टा अष्टचत्वारिंशेन श्लोकेन व्योमयानं विमानो स्त्री नारदाद्याः सुरर्षयः स्यात् सुधर्मा देवसभा पीयूषममृतं सुधा इत्यनेन श्लोकेन देवरथस्य द्वे नामनि, देवर्षेः एकन्नाम नारदः इति, देवसभायाः सुधर्मा इति सुधर्मा अपि च देवसभा इति नामद्वयम्, किञ्च अमृतस्य त्रीणि नामानि पीयूषम् अमृतं सुधा इति इमानि पठितानि। अद्यमान्यः अस्माकं क्रमे अष्टचत्वारिंशः पाठः अस्य स्वर्गवर्गस्य आरब्धो भवति। तत्र देवगङ्गायाः चत्वारि नामानि अस्माभिः आदौ पठनीयानि। ततः तत्र मेरुपर्वतविशेषस्य पञ्च नामानि पठनीयानि सन्ति। अग्रिमं पद्यं तावत् एवं भवति। मन्दाकिनी वियद्गङ्गा स्वर्णदी सुरदीर्घिका मेरुः सुमेरुर्हेमाद्री रत्नसानुः सुरालयः इति पश्यामः। मन्दाकिनी इत्यादीनां देवगङ्गा पर्यायवाचकानां शब्दानां कथं व्युत्पादनं करोति तत्र ग्रन्थकारः व्याख्याकारः रामाश्रमीकारः अथवा सुधाव्याख्याकारः। तत्र मन्दाकिनी इत्यादि मन्दाकिनी इति शब्दविषये कथयति। मन्दम् अकितुं शीलं यस्याः यस्याः शीलं नाम स्वभावः। मन्दम् अकितुम् अक कुटिलायां गतौ कुटिला गतिः अथवा वक्रा गतिः इति धातुः अत्र भवति मान्यः। तर्हि मन्द इति उपपदे अक् गतौ इति धातोः सुप्यजातौ निनिस्ताच्छील्ये इति तृतीयाध्याये एकं सूत्रम्। एतेन सूत्रेण णिनि प्रत्ययः क्रियते। मन्द अक् णिनि णिनेः इन् अवशिष्यते। मन्द अक् इन् अम् मन्दं मन्द अम् इति अमः तु लुक् भवति सुपोधातु प्रातिपदिकयोः इत्यनेन।
मंद अक् इन् णिनिः णित् अस्ति अतः कारणात् अद उपधायाः इत्यनेन अक् इति धातोः उपधाभूतस्य अकारस्य वृद्धिः जायते। आ मंद आक् इन् मंद आकिन् सवर्णदीर्घ अकस्सवर्णदीर्घ इत्यनेन मंदाकिन्। पुनः मंदाकिन् इति नकारान्तात् प्रातिपदिकात् नान्तलक्षणः ङीप् ऋन्नेभ्यो ङीप् इति सूत्रेण भवति। मन्दाकन् ई मन्दाकिनी मन्दाकिन्यौ मन्दाकिन्यः एवं रूपाणि भवन्ति। यदि कश्चन पुरुषः अस्ति यः मन्दम् अकितुं यस्य शीलम् अस्ति तर्हि सः तु मन्दाकी मन्दाकिनौ मन्दाकिनः। परन्तु मन्दाकिनी इति आख्या प्रसिद्धा सुरनद्याः कृते एव अस्ति। मन्द इत्यत्र तु मदि धातुः भवति अच् प्रत्ययान्तः सः मन्दशब्दः साधयिष्यते। तत् अग्रे नाम मन्दशब्दस्य व्याख्यानसन्दर्भे चर्चा क्रियेत। अस्तु, अग्रिमः शब्दः भवति वियद्गङ्गा इति। तस्य वियद्गङ्गा अपि च मन्दाकिनी इत्यत्र उपपदसमासः मान्यः। तत्र वियद्गङ्गा इति विषये कथयति। वियति वियतो वा गङ्गा। वियत् इति शब्दः भवति नपुंसकलिङ्गे आकाशार्थे। वि उपसर्गपूर्वकात् यम धातोः अन्येभ्योऽपि दृश्यते इति सूत्रेण क्विप् प्रत्ययं कृत्वा वियत् इति शब्दः सिद्धः भवति। आकाशपर्यायेषु अग्रे पठिष्यते एषः शब्दः विस्तरेण। वियति नाम आकाशे, वियतः नाम आकाशस्य, षष्ठी अस्ति वियतः। गंगा, गंगा शब्दः तु प्रसिद्धः अस्ति एव। तर्हि षष्ठी नाम सप्तमी समासः वा षष्ठी समासः वा क्रियते यदि तर्हि गंगा शब्दः सिद्धः। गंगा शब्दस्तु गम् धातोः गन्गम्यद्योः इति उणादिसूत्रेण गन् प्रत्ययान्तात् टापि सिद्ध्यति। अतः सप्तमी समासो वा षष्ठी समासो वा अत्र तत्पुरुषः स्वीकरणीयः। यद्गङ्गा तावदेव। अग्रिमः शब्दः भवति मान्यः स्वर्णदी इति। स्वः स्वर्गः, स्वर् इति अव्ययं भवति। तत् अस्माभिः स्वर्गस्य नामसु नाम तत्र स्वर्वर्गं वयं पठन्तः स्मः खलु, तस्य नामसु वयम् आदौ एव एतं शब्दं पठितवन्तः। तर्हि स्वः तस्य अर्थं कुर्वन्ति, पश्यन्तु। स्वर्गस्य इति नाम अव्ययम् अस्ति, स्वः इति अव्ययम् अस्ति। अस्य षष्ठीविभक्तेः एकवचनमपि स्वः एव भवति। अतः स्वर्गस्य इति अर्थः लभ्यते। अव्ययानां विभक्तिः वचनं लिङ्गं न भवति इति न भवति, परन्तु रूपे भेदः न भवति। अतएव सदृशं यल्लिङ्गेषु सर्वासु च विभक्तिषु वचनेषु च सर्वेषु यन्न व्येति तदव्ययम् इत्युच्यते। अतः स्वः अर्थात् स्वर्गस्य नदी एषा अस्ति। नदट शब्दात् टिड्ढाण इत्यादिना ङीत् कृत्वा नदी इति शब्दः सिद्धः भवति। नदट शब्दः तु तत्र टित्वेन पठ्यते सूत्रकारेण। अस्तु, तर्हि प्रकृते स्वः नदी षष्ठी समासः स्वीक्रियते। अत्रापि स्वः इत्यत्र मूलशब्दः स्वर् इति भवति। स्वर् नदी इति अवस्थायां
पूर्वपदात् संज्ञायामगात् इति सूत्रेण पूर्वपदस्थान् निमित्तात् पूर्वपदं किम् अस्ति अत्र स्वर अस्ति तत्र निमित्तं किम् अस्ति रेफः अस्ति तस्मात् परतः विद्यमानस्य नकारस्य नाम उत्तरपदे विद्यमानस्य नकारस्य नदी इत्यत्र विद्यमानस्य नकारस्य णत्वं भवति स्वर्णदी इति सिद्धं भवति समीचीनं नाम स्वर्गस्य नदी एषा वर्तते ततः सुरदीर्घिका इति अस्ति अग्रिमं नाम सुरदीर्घिका सुरदीर्घिका विषये किं कथयति अत्रापि षष्ठी समास कथनं करोति किं कथयति सुराणां दीर्घिका एषा अस्ति सुरशब्दः पूर्वं व्याख्यातः देवः देवाः सुराः तेषां दीर्घिका नाम वापी दीर्घिका वापि शब्दस्य पर्यायशब्दः भवति इति अग्रे कथयिष्यते तर्हि वापि नाम का इति चेत् क्वचित् अधुनापि स्यात् कदाचित् नगरेषु ग्रामेषु अरण्येषु प्राकृतिकं जलस्रोतः भवति तस्य एवं भवति स्टेप्स् भवन्ति एवं रीत्या पश्यन्तु एवं पुनः एकं स्टेप् अधः गच्छामः चेत् एवं कदाचित् भवन्तः दृष्टवन्तः स्युः पुनः अधः गच्छामः चेत् एवं पुनः अधः गच्छामः चेत् एवं पुनः एकं लघु स्टेप् अन्तः भवति तत्र नाम एतत् डीप्ली भवति अधः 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 पुनः वाप्याः भित्तिभ्यः एव तत्र जलं भूमितः निर्गच्छति अत्र वाप्यां सङ्कलितं भवति अतः वाप्याः नामान्तरेषु दीर्घिका इति पठितमस्ति दीर्घा इति शब्दात् कन् प्रत्यये सति दीर्घिका इति शब्दः साध्यते वापि पर्यायेषु अग्रे एष शब्दः पठिष्यते विस्तरेण पठिष्यते किञ्च दीर्घशब्दः अपि अग्रे पठिष्यते सः तु दृ इति शब्दात् घङ् प्रत्ययेन सिद्ध्यति दीर्घशब्दः टापि दीर्घा पुनः दीर्घा एव दीर्घिका इति दीर्घशब्दात् स्वार्थे कप्रत्ययं कृत्वा दीर्घिका इति शब्दः अपि सिद्धः भवति संज्ञार्थे कन् प्रत्ययं कृत्वा तर्हि एवमत्र षष्ठीसमासः अवगन्तव्यः नाम सुराणाम् एषा एका दीर्घिका इव अस्ति वापि इव अस्ति अतः एषा सुरदीर्घिका इति उच्यते इति नाम अस्ति समीचीनम् इमानि चत्वारि देवानां या गङ्गा अस्ति तस्याः गङ्गायाः नामानि उक्तानि या च गङ्गा भगीरथी तपसा भुवमानीता भुवम् आनीता भुवं प्रति आनीता सा तादृशी एषा देवगङ्गा इदानीं मेरुपर्वतस्य अपि अत्र पञ्चनामानि सन्ति खलु पञ्चनामानि सन्ति मेरोः सम्बन्धः अपि स्वर्गेण सह अस्ति अतः स्वर्गवर्गे तद्विषये अपि चर्चा क्रियमाणा वर्तते मेरुः इति अस्ति मिनोति उच्चत्वात् ज्योतिंषि ज्योतिः ज्योतिषी ज्योतिंषि नपुंसकलिङ्गे ज्योतिस् इति शब्दः भवति तर्हि मिनोति नाम कोऽर्थः तत्र धातुः भवति डुमिय प्रक्षेपणे नाम प्रक्षिपति उच्चत्वात् ज्योतिंषि अत्र प्रक्षेपशब्दस्य अर्थः नाम तस्य तथा उच्छ्रायः वर्तते मेरुपर्वतस्य
यत् यानि नक्षत्राणि सन्ति तानि नक्षत्राणि तस्य समीपे एव सन्ति। एवं भासते यत् तारामण्डले एव एषः मेरुपर्वतः स्यात् इति। यद्यपि तथा न भवति, नक्षत्राणि दूरे भवन्ति, परन्तु पृथ्वीतः वयं ये मानवाः मेरुसविधे गत्वा पश्यामः यदि, तर्हि तथा तत्र अनुभूयते। अथ प्रक्षेपणं नाम एषः स्व उच्छ्रायेण एतेषां नक्षत्राणाम् ऊर्ध्वं प्रति इतोपि प्रक्षेपणं कुर्वन्नस्ति एषः पर्वतः, अतः एषः मेरुः। एवमपि अर्थसङ्गतिः धातोः अर्थं पुरस्कृत्य कर्तुं शक्या। व्याख्यात्रा यथा तत्र व्युत्पत्तिः उक्ता तदनुसारम्। पर्वतविशेषः एषः भवति। तर्हि अत्र पश्यन्तु, मिय धातुः उक्तः, डुमिय इति धातुः उक्तः खलु। डुमिय ञकारस्य इति संज्ञा भवति हलन्त्यमित्यनेन डु एतस्य आदिनि टुडवः इत्यनेन मि इति अवशिष्यते। तर्हि मि इति अस्मात् धातोः तत्र पश्यन्तु, निपीभ्यान् रुः इति उणादिसूत्रेण रुप्रत्ययः भवति। सम्यक्। मि रु मीरु, तत्र आन्ध्रदेश देशे एकः शब्दः अस्ति मीरु, प्रायः भवच्छब्दार्थे। अस्तु, परन्तु अत्र तु तन्न, ततोपि अग्रे गन्तव्यं। मि रु इति अवस्थायां मि इति इति धातोः सार्वधातुकार्धातुकतेन सूत्रेण गुणः एकारः भवति। मेरु विभक्तिकार्ये कृते मेरुः इति रूपं सिद्धं भवति। समीचीनम्। अग्रे मुकुटस्य खण्डनमस्ति, तन्नापेक्षितम्। अग्रिमा आख्या भवति सुमेरुः। सम्यक्। सुमेरुर्हेमाद्रिरत्नसानुः सुरालयः एते। तर्हि द्वितीयं नाम पठनीयं सुमेरुः। तद्विषये तत्र किमपि नास्ति। तत्र सु इति उपसर्गः स्वीकृतश्चेत्, सु इति उपसर्गपूर्वकात् मि धातोः पूर्वोक्तरीत्या रुप्रत्ययः कृतश्चेत् सुमेरु इति शब्दः सिद्धः भवति। सुमेरुः इति उपसर्गान्तरनिवृत्त्यर्थम् उक्तम्। नाम सुमेरु इति शब्दे, नाम मेरु इति शब्दात् पूर्वं सु इति उपसर्गः दृश्यते, उच्यते। अत्र अन्यम् उपसर्गं योजयित्वा, यथा अन्य उपसर्गः यथा सु इति विहाय प्रपरा अपसम् इत्यादयः, प्रमेरुः इति न भवेत् इति तत्र सु इति उपसर्गः अपि दृश्यते मेरु इति शब्दात् पूर्वम्। अर्थः च सः एव, कः? मेरुः तावदेव। यतः कदाचित् उपसर्गाः धातोः अर्थमेव अनुसरन्ति, पृथक्तया अर्थं नापि प्रकटयन्ति। सम्यक्। यथा विशति, कोऽर्थः? विषप्रवेशने प्रविशति इत्येव अर्थः। तर्हि प्रविशति इत्यस्य को अर्थः? स एव अर्थः। तर्हि तत्र सः उपसर्गः तस्य अर्थमेव अनुसरति, धातोः अर्थमेव अनुसरति। अतः अत्र सुमेरुर्नाम मेरुः इत्येव। अग्रिमा आख्या हेमाद्रिः इति पठिता खलु। अत्र पश्यन्तु, तत्र षष्ठीसमासं कथयति। किं कथयति? हेम्नः अद्रिः, हेमाद्रिः इति कथयति। हेम किं भवति मान्याः? हेम, हेमनि, हेमानि स्वर्णस्य नाम भवति, गोल्ड्। हेम्नः अद्रिः अस्ति सः। तर्हि हेमन् अद्रि, हेम्नः अद्रि इति विग्रहः, हेमन्नस् अद्रिसु इति अलौकिकविग्रहः, षष्ठीसमासः, प्रातिपदिकसंज्ञासु ब्लुक् इत्यादिकं कृत्वा हेमन् अद्रि इति स्थिते न लोपः प्रातिपदिकान्तस्य इत्यनेन नकारस्य लोपः भवति। हेम अद्रि अकस्सवर्णे दीर्घः इत्यनेन सवर्णदीर्घः सति हेमाद्रिः इति रूपं सिद्धं भवति। सम्यक्। आम्, चत्वारि नामानि पठितानि। प्रथमं मेरुः, सुमेरुः, हेमाद्रिः, त्रीणि एव पठितानि खलु।
हाँ, मेरु सुमेरु रत्नसानु रत्नसानु इति विषये व्याख्याता किं कथयति आम् अत्र अस्ति खलु रत्नानि सानौ अस्य इति। तर्हि सानुः भवति पर्वतस्य भूभागविशेषः। स्नुः प्रस्थः इत्यादीनि तस्य नामान्तराणि भवन्ति। नाम एकः मुख्यः पर्वतः भवति, यथा हिमालयपर्वतः अथवा विन्ध्यपर्वतः अथवा किमपि मेरुः। तर्हि अ, सानुः नाम पर्वतस्य यः भूभागः भवति सः, यद्यपि सर्वोऽपि भूभागः एव, पर्वतः अपि स्वयं भूः एव, तथापि पर्वते विद्यमाना उपत्यका, उपत्यका नाम तस्मात् तुङ्गक्षेत्रात् अधः विद्यमानं क्षेत्र क्षेत्रम्, अथवा पर्वते समग्रेऽपि पर्वते विद्यमानः भिन्नः भिन्नः भूभागविशेषः, सः सानुः इत्युच्यते। तर्हि अस्य सानौ रत्नानि सन्ति, अतः एषः रत्नसानुः अस्ति। रत्नानि सानौ, षष्ठी सप्तमी अस्ति सानौ। अत्र बहुव्रीहिः, परन्तु व्यधिकरणबहुव्रीहिः अस्ति। व्यधिकरणे अपि सप्तमी विशेषणे बहुव्रीहौ इति सूत्रेण बहु सप्तम्यन्तस्य सानौ इत्यस्य पूर्वनिपातः न भवति, अतः तस्यापि अपवादः अस्ति, गड्वादिभ्यः परासप्तमी वाच्या इति। अतः गड्वादिगणे अस्य अन्तर्भावं कृत्वा सानौ इति सप्तम्यन्तस्य परनिपातः अवगन्तव्यः, एवमपि निर्वाहः करणीयः भवति शब्दानां पूर्वोत्तरनिपातादिनिर्णये। समीचीनम्। तत्र रत्नशब्दस्तु अग्रे यथाक्रमं बोधयिष्यते एव, तथापि तत्र रम् इति धातोः रमेस्तच अनेन सूत्रेण प्रत्ययः तस्य नकारादेशः भवति, रत्नशब्दः साधितः भवति। सानुशब्दस्तु तत्र सन् सेवायाम् इति धातोः द्रिसनिजनि इत्यादि उणादिसूत्रेण ण्युण प्रत्यये सति सिद्ध्यति। तत्सर्वमग्रे आगमिष्यति, यदा पर्वतपर्यायशब्दाः पठिष्यन्ते तदा। अन्तिमं नाम भवति सुरालयः। सः मेरुः सुरालयः नाम देवानाम् आलयः अस्ति, सुराणाम् आलयः वर्तते। सुरशब्दस्तु पूर्वं व्याख्यातः एव देवपर्यायेषु। आलीयते अस्मिन् इति आलयः आनवसरपूर्वक लीङ् धातोः ली धातोः आधारार्थकः ली धातोः अच् प्रत्यये सति लयशब्दः अपि सिद्धः भवति, आलयशब्दोऽपि सिद्धः भवति। आलयपर्यायेषु अग्रे पठ्येत। अत्र तु सुराणाम् आलयः इति षष्ठी समासः, तावदेव। सुरालयः विभक्तिकार्यं कृतं चेत् सुरालयः इति रूपं सिद्धं भवति। एवञ्च एतेन ऊनपञ्चाशेन पद्येन अस्माभिः गङ्गानामानि मेरुनामानि च पठितानि। विषयकाः यदि प्रश्नाः सन्ति कृपया वदन्तु। अपि च समूहे ये प्रश्नाः पृष्टाः सन्ति तान् अहं समूहे एव वदिष्यामि। एका प्रार्थना अस्ति, रजनीश्जी अथवा केपि भवन्तः सप्ताहस्य मध्ये कदाचित् स्मारयन्ति चेत् अहं तर्हि बुद्धौ आयाति पुनः समयं स्वीकृत्य अवश्यं तेषां सर्वेषां प्रश्नानाम् उत्तरं तत्र समूहे दास्यामि। अतः सप्ताहस्य मध्ये तत्र बुधवासरे वा अथवा मङ्गलवासरे वा कदाचित् स्मारयन्ति चेत् स्मरणे कदाचित् स्वयमपि तिष्ठति, परन्तु कार्येषु अग्रे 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 एवं भवति। अद्य तावत् अद्यतनपाठमादाय कश्चन प्रश्नः यदि भवतां कृपया उपस्थाप्यतां मान्यः, अन्यथा मङ्गलाचरणं कुर्मः। महोदय नमस्ते महोदय, केचन प्रश्नाः सन्ति महोदय। मन्दाकिनी इत्युक्ते किमर्थं महोदय? या मन् नदी वक्रं वक्रं मन्दम् अकितुं शीलम् अस्याः अक कुटिलायां गतौ, नाम या मन्दं कुटिलां गतिं करोति।
कुटिला नाम वक्रा, सर्पाकृतिः भवति खलु। एवम् आम् एवम् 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 एवं नदी एषा वक्रता इत्युच्यते, अथवा कौटिल्यं कुटिलता इत्युच्यते। क्रोशं कुटिला नदी इति अपि तत्र कालाध्वनोरत्यन्तसंयोगे इत्यत्र अस्ति। उपपदसमास इति भवान् उक्तवान् खलु, आमाम्। कथम्? मन्दमिति उपपदमस्ति अक अत्र। अक इति दृश्यते इति वा? अक तदपि हा, मन्दमिति उपपदमस्ति अत्र। मन्दम् अकितुं मन्दम्। शीलम् अस्याः। मन्दमिति उपपदे सति अकधातोः णिनि प्रत्ययः, एषः च णिनिः धातोः विधीयते। उपपदमतिम्। उपपदं च किम्? तत्रोपपदं सप्तमी स्थम्। तत्र नाम कुत्र? धातोः अधिकारे सप्तम्यन्तेन निर्दिष्टं यत् पदं तद् उपपदम्। तर्हि धातोः अधिकारे इदं सूत्रं पठितं किं? सुप्यजातोऽनिनिस्ताच्छील्ये, तत्र सुपि इति सप्तम्यन्तम् अस्ति, तेन सप्तम्यन्तेन तत्र सुबन्त सुबन्तम् अत्र निर्दिश्यते, तत् किं? मन्दम् मन्दम्। इति। अतः अयम् उपपदसमासः इति। समीचीनम्। महोदय एकः अन्यः प्रश्नः अस्ति महोदय आम् वियति वियति गङ्गा इति आम्। अ, यः सप्तमी तत्पुरुषसमासः अस्ति महोदय अत्र योगविभागं कृत्वा सप्तमी सत्यं तत्पुरुष सत्यं सत्यं योगविभागः अथवा सप्तमी समासः प्रकारान्तरेण अपि वक्तुं शक्यते। केवलसमासः, केवलसमासे सर्वेपि समासाः अन्तर्भवन्ति। सः सुपा तावदेव, सोऽपि एकः विषयः अस्ति। अस्तु अस्तु यथा एकः आं यथा महोदय सिद्धान्तकौमुद्याम् अन्योन्याश्रयदोषपरिहाराय हलन्त्यमिति सूत्रमावृत्तम्, तस्य द्विधा विग्रहः क्रियते। हलि अन्त्यम् इति सप्तमी योगविभागेन समासः उच्यते। विग्रहः तु एकधा एव क्रियते, परन्तु समासः द्विधा उच्यते। सप्तमी इति योगविभागेन समासः, अथवा सुप्सुपा अर्थात् सहसुपा इत्यनेन केवलसमासः। अतः अत्रापि तथा उभयतः कर्तुं शक्यते। अस्तु अस्तु महोदय महोदय एकः अन्यः प्रश्नः अस्ति महोदय दीर्घिका हा इति हा हा हा। दीर्घिका इदं पदं महोदय अत्र महोदय स्वार्थे कन् नो चेत् कप् प्रत्ययः अस्ति चेत् प्रकारद्वयेन महोदय हा, शब्द सिद्ध सर्वप्रातिपदिकेभ्यः स्वार्थे कन् वक्तव्यः इति वार्तिकमस्ति। अतः स्वार्थे कन् प्रत्ययः स्वीकर्तुं शक्यते। नकारस्य इति संज्ञा भवति क इति। अस्तु अस्तु महोदय पुनः स्वार्थेऽपि अस्ति, अत्र परन्तु संज्ञायामपि दृश्यते। संज्ञायां चेत् संज्ञायाम् इति सूत्रमेव द्रष्टव्यं तर्हि तत्र। वदतु। महोदय पुनः अत्र यः ह्रस्वईकारः अस्ति हा, दीर्घिका प्रत्ययस्थात् कात् पूर्वस्यात् इदाप्यसुपः अनेन सूत्रेण भवति महोदय। अस्तु अस्तु महोदय हा, अवगतम् अवगतं महोदय अस्तु धन्यवादः महोदय अस्तु। अवगतम् तर्हि सम्यक् अत्र अद्य अन्येऽपि केचन आगताः, यथा शङ्करी वर्या आगतवती, धन्यवादाः। उमाजी तु आगच्छति। एतत् किमस्ति? MEG HRAJ मेघराज सिंगी। मेघराज सिंगी। मान्यः भवतां परिचयः? अस्तु, चिन्ता नास्ति। अस्तु, भवन्तः ये केऽपि स्वागतम् अस्ति भवताम्। अग्रेपि आयान्तु अनवरतं कक्षासु, तेन सहाध्यायिनाम् अस्माकं च पठने पाठने उत्साहः भवेत्। शुभदिनं, मङ्गलाचरणं कुर्मः। ॐ। महो- हाँ जी, किं वदति? महोदय एका अन्तिमः शङ्का अस्ति महोदय मेरुपर्वतस्य तत्र महोदय मुकुटस्य खण्डनं कृतं महोदय ततः अग्रे एकः पङ्क्ति अस्ति महोदय तस्य को अर्थः महोदय का पङ्क्तिः अस्ति? महोदय फलकं यदि हम्म, उज्ज्वलदत्तादौ आमाम् अस्य सूत्रस्य अनुपलब्धेः। आं महोदय आं महोदय उज्ज्वलदत्त
तादौ नाम एतत् सूत्रमेव नास्ति। तर्हि उज्ज्वलदत्तः कः? कश्चन सम्पादकः स्यात्, द्रष्टव्यम्। उणादिसूत्राणां सम्पादकः स्यात् कश्चन। अतः मापो रुरिच्च इति सूत्रं मुकुटेन स्वयमेव कल्पितं, तथा न करणीयम् इति भावः तत्र तावदेव। अथवा अस्तु उज्ज्वलदत्तः कश्चन ग्रन्थः स्याद् वा द्रष्टव्यम्। अस्तु अस्तु महोदय, अस्तु, धन्यवादः महोदय। अस्तु। यस्य ज्ञानदया सिन्धोरगाधस्यानघा गुणाः सेव्यतामक्षयो धीराः सश्रिये चामृताय च। एवञ्च अमरकोशः इत्याख्यस्य ग्रन्थस्य प्रथमकाण्डस्य स्वर्गवर्गस्य तत्र अस्माकं क्रमे 48 एष पाठः सम्पन्नताङ्गतः। 49 एषः श्लोकः अस्माभिरद्य पठितः। अग्रिमकक्षायाम् अग्रिमं विषयमादाय पुनः उपस्थिताः भविष्यामः। तावता नमः सर्वेभ्यः भवद्भ्यः श्रोतृभ्यः मान्यः। शुभदिनम्।